श्रीगुरुभ्यो नमः। दृश्यते तु इत्यनेन सिद्धान्तः कर्तव्यः। पूर्वपक्षः आसीत् ब्रह्मणः प्रपञ्चं प्रति उपादानत्वं नैव वक्तुं शक्यते अत्यन्तविलक्षणत्वात्। तच्च विलक्षणत्वं श्रुतिसिद्धञ्च अस्ति, तस्मात् विलक्षणत्वमेव नास्ति इत्युक्त्वा परिहारोऽपि न कर्तुं शक्यते। अतो गत्वा चेतनत्व अचेतनत्वकृतं वैलक्षण्यम् इह विवक्षितम् इति मन्तव्यम्। तर्हि तत्र खण्डनाय सूत्रम् आरभ्यते। दृश्यते तु इति। दृश्यते इत्यनेन लोके दृश्यते इत्यर्थः। भवदुक्तायाः व्याप्तेः व्यभिचारः दृश्यते। कस्याः व्याप्तेः इत्युक्ते चेतनस्य अचेतनं प्रति उपादानत्वं न सङ्गच्छते इत्यस्याः व्याप्तेः। चेतनस्य अचेतनं प्रति उपादानत्वम् अचेतनस्य चेतनं प्रत्युपादानत्वम् एतद्द्वयमपि लोके दृश्यते इति कृत्वा व्याप्तेः व्यभिचारादेव तथा कोऽपि नियमो नास्ति इति अभिप्रायः। तु शब्दः पक्षं व्यावर्तयति। यदुक्तं विलक्षणत्वात् नेदं जगत् ब्रह्मप्रकृतिकम् इति नायमेकान्तः। पश्यन्तु, नायमेकान्तः इत्युक्ते एवं कोऽपि निर्णयो नास्ति, व्याप्तिर्नास्ति इत्येव। कुतः? दृश्यते हि लोके चेतनत्वेन प्रसिद्धेभ्यः पुरुषादिभ्यो विलक्षणानां केशनखादीनाम् उत्पत्तिः। चेतनत्वेन प्रसिद्धेभ्यः पुरुषादिभ्यः केशनखादयः उत्पद्यन्ते। श्रुत्या एव प्रदर्शितमिदं। पुरुषात् केशलोमानि उत्पद्यन्ते। अचेतनत्वेन च प्रसिद्धेभ्यो गोमयादिभ्यो वृश्चिकादीनाम् उत्पत्तिः इति च। अचेतनात् चेतनस्य उत्पत्तिरपि दृश्यते। गोमयादिभ्यः वृश्चिकादीनां कीटानाम् उत्पत्तिः दृश्यते। एवञ्च चेतनात् चेतनस्य अन्यं प्रति उपादानत्वं नास्ति। अचेतनस्य एवं चेतनस्य अन्यं प्रति अचेतनं प्रति उपादानत्वं नास्ति इति वा अचेतनस्य चेतनं प्रति उपादानत्वं नास्ति इति वा वक्तुं न शक्यते लोके व्यभिचरितत्वात् इति। शरीरादिभ्यः एव केशनखादीनाम् उत्पत्तिरस्ति। एवं अतः सत्यम् इदम् आपाततः उक्तम्। एतदुपरि प्रश्नः क्रियते। चेतनसम्बन्धः अपेक्षते। न पश्यन्तु, अत्र विव्यक्तचैतन्यसम्बन्धः अपेक्षते। अत्र अयं दृष्टान्तः कथं योजनीयः इति तु चिन्त्यते अग्रे। ननु अचेतनान्येव पुरुषादिशरीराणि अचेतनानां केशनखादीनां कारणानि, अचेतनान्येव च वृश्चिकादिशरीराणि अचेतनानां गोमयादीनां कार्याणि इति। पश्यन्तु, अत्र उपरि प्रश्नः क्रियते। एतद्दृष्टान्तद्वयम् असङ्गतमेव। व्याप्तेः व्यभिचाराय व्यभिचारनिरूपणाय एतत् स्थलद्वयं नैव उपयुज्यते। यतोहि भवता उक्तं चेतनात् पुरुषात् केशनखादीनि उत्पद्यन्ते अचेतनानि इति। किं चेतनादित्यस्य कोऽर्थः? आत्मनः सकाशात् उत्पद्यते वा? केशनखादीनि आत्मनः सकाशात् उत्पद्यन्ते वा? न उत्पद्यन्ते, किन्तु शरीरादेव उत्पद्यन्ते। तर्हि शरीरं तु अचेतनमेव, जडमेव। तथा च उक्तस्थलेपि जडादेव जडोत्पत्तिरुक्ता उदाहृता भवति। मया तु चेतनात् अचेतनस्य उत्पत्तिः कथम् इति पृष्टं। तदर्थं भवता तस्याः तत्र व्यभिचारकरणाय व्यभिचारप्रदर्शनाय स्थलं नोदाहृतम्। एवमेव अचेतनात् चेतनस्य उत्पत्तिर्भवति इति भवता उक्तं। गोमयात् वृश्चिकोत्पत्तिर्भवति इति। अत्रापि गोमयस्य अचेतनस्य किं प्रति उपादानत्वं? वृश्चिकः इति कश्चित् कीटः, तस्य आत्मा वर्तते। तत्र आत्मांशं प्रति उपादानत्वं नास्ति, शरीरांशं प्रत्येव। शरीरञ्च जडमेव। तदेव पृष्टम्। एवञ्च तदपि न उपयुज्यते इति एतत् इदानीं प्रश्नः क्रियते। ननु अचेतनान्येव पुरुषादिशरीराणि
अचेतनानां केशनखादीनां कारणानि शरीरमेव तत्र कारणं न तु आत्मा एवं चेतनान्येव वृश्चिकादिशरीराणि न अचेतनान्येव वृश्चिकादिशरीराणि चेतनानां अचेतनानां गोमयादीनां कार्याणि अचेतनस्य कार्यम् अचेतनमेव उभयत्रापि अचेतनयोरेव कार्यकारणभावः उक्तः न तु चेतनयोः न वा चेतना अचेतनयोः इति चेत् उच्यते एवमपि किञ्चित् अचेतनं चेतनस्य आयतनभावम् उपगच्छति किञ्चित् न इत्यस्त्येव वैलक्षण्यम् इति किञ्चित् अचेतनं चेतनस्य आयतनभावम् उपगच्छति किञ्चित् न इत्यस्त्येव वैलक्षण्यम् अनेन किं समाधानमुक्तं प्रश्नः समीचीनः परन्तु किं समाधानमुक्तम् इति किञ्चित् चिन्तनीयम् वैलक्षण्यमुक्तमेव अत्र पीठिकारूपेण अन्यदपि किञ्चित् वक्तव्यं पूर्वमपि चेतनत्वेन प्रसिद्धेभ्यः इत्येव उक्तम् आम् वस्तुतः चेतनत्वेन नाम चेतनम् इति तस्य सर्वस्य शब्दस्य उपयोगः अस्ति पश्यन्तु नाम लोकतः तथा प्रसिद्धिरस्ति प्रसिद्धिरस्ति इति प्रसिद्धिमात्रं पर्याप्तं वा इत्युक्ते पर्याप्तमिति वक्तव्यं यतोहि अत्र पश्यन्तु वैलक्षण्यं वर्तते चेत् उपादानोपादेय भावो न घटते इति पूर्वपक्षिणाम् आशयो वा एवं सामान्यतः वक्तुमेव न शक्यते प्रष्टुमेव न शक्यते वैलक्षण्यं वर्तते चेत् उपादानोपादेय भावो न भवति इति सामान्यतः कोऽपि न्यायो नास्ति तदादौ अवगन्तव्यं यतोहि यत्किञ्चित् वैलक्षण्यं तु उपादान उपादेयोर्भवत्येव तत् केनापि वारयितुं न शक्यते तर्हि किं वैलक्षण्यं न भवेत् इत्युच्यते पूर्वपक्षिणा इति चिन्तनीयम् उपादानगता या जातिः सा उपादेये अनुवर्तते इति अपेक्षा अस्ति वा पूर्वपक्षिणां का अपेक्षा इति विचार्यमाणे इयमपि अपेक्षा पूर्वपक्षिणा प्रदर्शयितुं न शक्यते यतः इदानीं साङ्ख्यवेदान्तिनोर्मध्ये विवादे सति नैयायिकादयः तटस्थाः मध्यस्थाः कर्तव्याः नैयायिकानां रीत्या पश्यन्तु तन्तुगता या तन्तुत्वजातिः सा पटे अनुवर्तते वा नास्ति तथापि तन्तूनां पटं प्रति उपादानत्वम् उच्यते पटे तन्तुत्वं नास्ति तन्तुष्वेव तन्तुत्वमस्ति एवञ्च उपादानगता या असाधारणजातिः तन्तुत्वजातिः सा उपादेये वर्तते इति कोऽपि नियमो नास्ति क्वचित् तथा दृश्यते सुवर्णेन यदा कुण्डलं क्रियते तत्र उपादानेपि सुवर्णत्वमस्ति उपादेयेपि सुवर्णत्वमस्ति भवेत् कुत्रचित् भवति कुत्रचित् न भवति इत्येव सर्वत्र तथा कोऽपि नियमो नास्ति उपादानगतः असाधारणो धर्मः उपादेये अनुवर्तनीयः तदानीमेव उपादानोपादेयभावः इति तु नियन्तुं केनापि न शक्यते क्वचित् तथापि दृश्यते क्वचित् अन्यथापि दृश्यते इत्येव लोके तर्हि यादृशसामग्र्या कार्यं जायते तदुपादानं तत्र उपादानलक्षणम् अस्ति चेत् उपादानत्वं वक्तव्यम् उपादानत्वलक्षणे एतत् सर्वं नैव प्रवेशनीयञ्च कार्यतादात्म्येन कारणत्वं साङ्ख्यं प्रति उच्यते चेत् तथैव वक्तव्यं नैयायिकानां तु व्यवस्था कथमस्ति समवायसम्बन्धेन कार्यजनकत्वम् उपादानत्वं समवायिकारणत्वं तावदेव तत्र लक्षणे इदं सर्वं प्रविष्टं नास्ति इति तु सर्वैरपि अङ्गीकर्तव्यं साजात्यं वैजात्यम् एतत् सर्वं उपादानत्वलक्षणनिरूपणाय नापेक्ष्यते तथापि पूर्वपक्षिणा अयं प्रश्नः कुतः कृतः स्यात् इति विचार्यमाणे एतावदेव अन्ततो गत्वा अस्ति किं चेतनस्य अचेतनं प्रति उपादानत्वं नास्ति एतावदेव तर्हि चेतनत्व अचेतनत्वकृतं वैलक्षण्यं यदि अस्ति तर्हि तयोरुपादान उपादेय भावो न सङ्गच्छते तावदेव चेतनत्व अचेतनत्वकृतं वैलक्षण्यम् आभूत् उपादान उपादेयो इदमेव अन्ततो गत्वा
अस्मान् प्रति आपादनीयं परैः। तदानीमपि वयं वदामः मया तु आत्मनः उपादानत्वम् अन्यं प्रति उच्यते। आत्मनः इत्युक्ते परमात्मनः ब्रह्मणः उपादानत्वम् उच्यते। तस्य तु चेतनत्वं नास्ति, चैतन्यरूपत्वात्। इदमपि वक्तुं शक्यते खलु। चैतन्यं तत्, चैतन्यस्वरूपं तत्, तस्य चेतनत्वं नास्ति। चेतनत्वं नाम किं? चैतन्यवत्वं। चैतन्यं नाम ज्ञानं, ज्ञानवत्वं खलु चेतनत्वं। मया तु ब्रह्मणः ज्ञानवत्वं नोच्यते, ज्ञानत्वमेव चैतन्यत्वमेव चैतन्यरूपमेव तत्। चैतन्यरूपात् पदार्थात् न जायते इति किमर्थं वक्तव्यं तत्र? नाम भवतां तु चेतनस्य भवतां दृष्ट्या नैयायिकादीनां चैतन्यपदार्थस्य उपादानत्वमेव अप्रसिद्धम्। अप्रसिद्धिशङ्का क्रियतां कदाचित्, परन्तु चेतनस्य उपादानत्वं तत्रैव दृष्टं, चेतनस्य अचेतनं प्रति उपादानत्वं नैव दृष्टम्। एवं रूपेण व्याप्तिर्न प्रष्टुं शक्यते। इदम् अन्ततो गत्वा पर्यवस्यति, चेतनत्वेन प्रसिद्धात् अचेतनत्वेन प्रसिद्धस्य उत्पत्तिर्भवति इति न दृष्टम् इति भवता अन्ततो गत्वा मां प्रति आपादनीयम्। अत एव भाष्यकारैरपि प्रसिद्धः इति शब्दः प्रयुक्तः। चेतनत्वेन प्रसिद्धात् पदार्थात् अचेतनत्वेन प्रसिद्धस्य उत्पत्तिर्न भवति इति लोके दृष्टम्। ब्रह्म तु चेतनत्वेन प्रसिद्धं, यद्यपि चैतन्यरूपं तत् शास्त्रेण उच्यते, परन्तु चेतनम् इत्यपि प्रसिद्धिरस्ति खलु। चेतनत्वेन व्यवहारविषयः सः भवति। आत्मा यद्यपि चैतन्यरूपः तथापि चेतनत्वेन व्यवहारविषयो भवति, तावदेव वक्तव्यं। तथा च चेतनत्वेन व्यवहारविषयः यः वर्तते पदार्थः चेतनत्वेन प्रसिद्धः, तस्मात् पदार्थात् अचेतनत्वेन प्रसिद्धं न उत्पत्तुमर्हति इति भवता नियमः कर्तव्यः। यद्येवं नियमः क्रियते तस्य व्यभिचारः मया प्रदर्श्यते इत्येव भाष्यकाराणाम् आशयः। भाष्यकाराणामिति न, सूत्रकाराणां दृश्यते तु इति। तदानीम् अयं दृष्टान्तः सङ्गच्छते। यतोहि चेतनत्वेन प्रसिद्धं शरीरादिकमपि न हि केवलम् आत्मानं स्वीकृत्य किञ्चित् अस्माभिः निरूपयितुं शक्यते, दृष्टान्तः प्रदर्शयितुं शक्यते। अतः लोकप्रसिद्ध्यनुसारेण यदा वक्तव्यं तदा चेतनत्वेन प्रसिद्धं वर्तते शरीरादिकं, तस्मात् अचेतनत्वेन प्रसिद्धाः केशनखादयः उत्पद्यन्ते। एवमेव अचेतनत्वेन प्रसिद्धं भवति गोमयादिकं, ततः चेतनत्वेन प्रसिद्धाः वृश्चिकादयः। शरीरमेव उत्पद्यमानांशस्तु शरीरमेव अङ्गीक्रियते, परन्तु तत् शरीरं कीदृशं? चेतनत्वेन प्रसिद्धं तदुत्पद्यते इति। एवञ्च अन्ततो गत्वा किं वैलक्षण्यं प्रदर्शितम् इति चेत् भोगायतनात् अभोगायतनम् उत्पद्यते, अभोगायतनात् भोगायतनम् उत्पद्यते। इदञ्च महद्वैलक्षण्यं लोके केनापि परिहर्तुं न शक्यते। भोगायतनात् अभोगायतनम् उत्पद्यते तावदेव। अत्र पश्यन्तु, इदं भोगायतनं वर्तते, किं? पुरुषशरीरं। ततः उत्पद्यमानं केशनखादिकं कस्यापि भोगायतनं न, तस्मात् तत् चेतनत्वेन प्रसिद्धं न। भोगायतनमिति मया किमर्थम् उक्तं? लोके चेतनत्वेन किं प्रसिद्धं? केवलः आत्मा चेतनत्वेन न प्रसिद्धः, शरीरमेव चेतनत्वेन प्रसिद्धं। केवलः आत्मा नैव प्रसिद्धः लोके। लोके खलु लोकानुसारेण अस्माकं युक्तिः प्रवर्तनीया अस्ति। लोके कथं प्रसिद्धिः इति पृष्टे केवलः आत्मा नैव प्रसिद्धः भोः, नैव प्रसिद्धः। लोके इदं चेतनम् इदम् अचेतनम् इत्ययं विभागः लोके प्रसिद्धः इत्युच्यते। सोऽपि विभागः किं कृतः? किञ्चित् भोगायतनं किञ्चित् अभोगायतनम् इत्येव। अस्याः अपि प्रसिद्धेः अयमेव अभिप्रायः। लोके वयं चेतनाः इति वदामः। वयं नाम अस्मत्शब्देन किं व्यवह्रियते? आत्मविशिष्टं शरीरम् इत्येव। आत्मविशिष्टम् इत्यपि लोकरीत्या नास्ति, शास्त्ररीत्या उच्यते शरीरम् इत्येव। मरणानन्तरम् इदमपि अचेतनम् इत्युच्यते।
मरणात् शरीरव्यतिरिक्त आत्मविषयक प्रसिद्धिरस्ति खलु, कदाचित् अस्ति कदाचित् नास्ति। शास्त्रप्रसिद्धिः सा केवलस्य आत्मनः लोके प्रसिद्धिर्नास्ति। लौकिकानामपि तदस्तु भोः, तद् लौकिकानामपि शास्त्रादेव खलु प्रसिद्धिः। लोके चेतनमिति व्यवहारयोग्यं किम् इति पृच्छामि। शास्त्रे शास्त्रानुसारेण आत्मनः प्रसिद्धत्वेपि लोके लोकानुसारेण यदा अस्माभिः वक्तव्यं भवति, युक्तिः इति लोकानुभवानुसारेण उच्यमानः कार्यकारणभावः खलु युक्तिः, पूर्वमेव उक्तं। तर्हि लोके अज्ञानामपि शरीरव्यतिरिक्तः आत्मा न प्रसिद्धो वा कदाचिदपि। शरीरव्यतिरिक्तः आत्मा प्रसिद्धः भवतु, तथापि अहं जानामि इति आत्मानमेव खलु मन्यते। आत्मानं मन्यते इति विशिष्य न वक्तुं शक्यते। लोकव्यवहारे चेतनशब्देन किं व्यवह्रियते इति शरीरमेव, अथवा आत्मा व्यवह्रियतां, शरीरमपि व्यवह्रियते वा न वा, मम तावदेव अपेक्षते। पर्याप्तम्। आत्मा शास्त्रानुसारेण अवगतः लौकिकेनापि, सोऽपि आत्मानम् अवगच्छति, अस्तु, तम् अवगमं न वारयामः। केवलस्य आत्मनः शरीरादि सर्वस्मात् व्यतिरिक्तस्य आत्मनः लोके प्रसिद्धिरस्ति चेदपि तत् शास्त्रादेव। अस्तु, तां शास्त्रादि लब्धां प्रसिद्धिमपि स्वीकुर्मः। तां प्रसिद्धिमादाय आत्मनोपि चेतनत्वव्यवहारः अस्ति, शरीरातिरिक्तस्य आत्मनः चेतनत्वव्यवहारः अस्ति इत्यपि अङ्गीकुर्मः। शरीरस्य अस्ति वा न वा इति पृष्टे अस्ति इत्येव वक्तव्यं। लोके चेतनाचेतनविभागः यः प्रसिद्धः उच्यते सः अन्ततो गत्वा शरीरमादायैव तदेव प्रदर्श्यते। इदं चेतनम् इदमचेतनं, घटादीन् दृष्ट्वा इदमचेतनम् इति वदन्ति। अस्मदादीनां शरीरं दृष्ट्वा, अस्मदादीन् दृष्ट्वा, शरीरमित्यपि न वक्तव्यम्, अस्मदादीन् दृष्ट्वा, दृष्ट्वा इत्यस्य शरीरं दृष्ट्वा इत्येव अर्थः, तथा उक्तं तावदेव। शरीरं दृष्ट्वा अथवा अस्मदादीन् दृष्ट्वा इमे चेतनाः, इदं सर्वम् अचेतनम् इति वदन्ति। चेतनाः नाम शरीराभिप्रायेणैव लोके व्यवहारः। एवञ्च चेतनत्वेन प्रसिद्धं किम् इति द्रष्टव्यं। तर्हि भोगायतनमेव चेतनत्वेन प्रसिद्धं, यद् अभोगायतनं तद् अचेतनत्वेन प्रसिद्धम् इत्येव वक्तव्यं। जीवः अजीवः, जीवी न जीवी इत्येवं लोके, घटस्तु न जीवी, न जीवति, प्राणसञ्चारो नास्ति। प्राणसञ्चारो नास्ति इत्युक्ते चेतनत्वं नास्ति। प्राणसञ्चारं दृष्ट्वा अनुमाय वा चेतनत्वं वदन्ति लोके, नो चेत् न इति वदन्ति। तर्हि चेतनं प्रति अचेतनम् उपादानं वा न वा, अथवा अचेतनं चेतनं प्रति उपादानं वा, चेतनम् अचेतनं प्रति उपादानं वा इति पृच्छायां युक्तिः यदि पर्यालोचनीया तर्हि लोके कथं प्रसिद्धिः इत्येव वक्तव्यं। लोके तु विशिष्टस्यैव प्रसिद्धिः, न तु केवलस्य। चेतनत्वेन प्रसिद्धिः, सार्वजनीनप्रसिद्धिः तथैव। आत्मा तु केवलः आत्मा इति पदार्थस्तु न लोकसिद्धः, तत् शास्त्रेणैव अवगन्तव्यः। यदि शास्त्रेणैव जायमानम् अवगमम् आदाय भवतः प्रश्नश्चेत् तर्हि शास्त्रम् अन्यदपि किञ्चित् वदति। ब्रह्मणः जगत्कारणत्वं वदति, तदपि त्वया श्रोतव्यमेव शास्त्रभक्तेन। शास्त्राज्जायमानम् आत्मतत्त्वम् आदाय प्रश्नश्चेत् शास्त्रमेव तदपि वदति। आत्मतत्त्वं ब्रह्मस्वरूपं यदस्ति तज्जगतः उपादानम् इत्यपि वदति, तदपि श्रोतव्यं। तन्न मया न श्रूयते इति वक्तुं न शक्यते शास्त्रभक्तेन। तस्मात् शास्त्रभक्त्या अयं प्रश्नः क्रियते इति न, लोकदृष्ट्या प्रश्नः क्रियते इत्येव खलु वक्तव्यं। युक्त्या पृच्छ्यते इति। युक्तिर्नाम का? लोकानुभवात् सङ्गृहीतः कार्यकारणभावः। लोकानुभवस्तु कीदृशः इत्युक्ते इदानीम् चेतनस्य अचेतनं प्रति उपादानत्वं नास्ति इति लोकप्रसिद्धिरस्ति इति भवता उक्तं। तथा न इति व्यभिचारः प्रदर्श्यते। भोगायतनं किञ्चित् अभोगायतनस्य उपादानं दृश्यते। इदं च महद्वैलक्षण्यं, लोके वारयितुमेव न शक्यते। चेतनत्वेन प्रसिद्धात् पुरुषात् शरीरात् जायमानम् अचेतनं केशनखादिकं कस्यापि जन्तोः भोगायतनं न। एवञ्च भोगायतनाद् अभोगायतनम् उत्पद्यते, अभोगायतनाच्च भोगायतनम् उत्पद्यते। वृश्चिकं
वृश्चिकस्तु भोगायतनं कस्यचित् जन्तोः भोगायतनं भवति शरीरम् इदानीं पश्यन्तु शरीरांशमादाय एव विशिष्य उच्यते तथैव वक्तव्यं चेत् तथैव उच्यते गोमयस्तु कस्यापि भोगायतनं न एवञ्च भोगायतनात् अभोगायतनम् उत्पद्यमानं दृश्यते तस्मात् वैलक्षण्यं मया उक्तमेव इति सः पृच्छेत् भोः भोगायतनात् अभोगायतनम् उत्पद्यते इति भवता वैलक्षण्यं प्रदर्शितम् अभोगायतनाच्च भोगायतनम् उत्पद्यते इति एतेन किं प्रयोजनं मया तु चेतनात् अचेतनम् न उत्पद्यते इति खलु पृष्टं भवता अन्यदुच्यते पृष्टादपेक्षया अन्यदेव उच्यते इति चेत् तथा न चेतनात् इति भवता उच्यते चेतनं नाम किं भोगायतनमेव लोके चेतनम् इति प्रसिद्धम् अभोगायतनमेव लोके अचेतनम् इति प्रसिद्धम् अतः चेतनात् अचेतनम् उत्पद्यते इत्येव मया उपपादितं भवति भोगायतनात् अभोगायतनम् उत्पद्यते इति प्रदर्शयता मया चेतनात् अचेतनम् उत्पद्यते इत्येव प्रदर्शितं भवति तस्मात् चेतनात् अचेतनस्य उत्पत्तिः लोके दृष्टा अतः तथा न भवति इति कोऽपि नियमो नास्ति तस्मात् तर्कविरोधो नास्ति इति एवं रूपेण अस्य अभिप्रायः वक्तव्यः अत एव भाष्यकारैः दृश्यते हि लोके चेतनत्वेन प्रसिद्धेभ्यः इति प्रसिद्धिशब्दः योजितः उच्यते इत्यारभ्यापि किं प्रतिपादितम् उपरि प्रश्नं कृत्वा अनन्तरं तत्समाधानार्थम् उच्यते किमुक्तम् एवमपि किञ्चित् अचेतनं चेतनस्य आयतनभावम् उपगच्छति आयतनभावम् उपगच्छति अस्यैव अर्थः मया उक्तः भोगायतनभावम् उपगच्छति अचेतनस्य चेतनं किञ्चित् अचेतनं चेतनस्य आयतनभावम् उपगच्छति अचेतनं नाम गोमयादिकं चेतनस्य वृश्चिकादि कीटस्य आयतनभावम् उपगच्छति भोगायतनं भवति इत्यर्थः भोगायतनम् इत्यभिप्रायेणैव चेतनत्वव्यवहारः लोके तथा च इदं वैलक्षण्यं तु अस्त्येव एवञ्च भवता यादृशं वैलक्षण्यं पुरस्कृत्य प्रश्नः कृतः तादृशं वैलक्षण्यं पुरस्कृत्यैव मया समाधानमपि उक्तम् इति आशयः एवमेव इदम् अवगन्तव्यम् अन्यथा भाष्यकारैः किमुक्तम् इति सम्यक् न ज्ञातुं शक्यते आपाततः किमपि उक्त्वा अग्रे गतम् इत्येव स्यात् तथा न इति ज्ञातव्यं महाश्चायं पारिणामिकः स्वभावविप्रकर्षः पुरुषादीनां केशनखादीनां च स्वरूपादिभेदात् केशनखादीनां पुरुषाणां च स्वरूपे महद्वैलक्षण्यमस्ति किं वैलक्षण्यम् इदमेव पारिणामिकः स्वभावविप्रकर्षः पारिणामिको नाम परिणामकृतः स्वभावविप्रकर्षो नाम स्वभाववैलक्षण्यं महत्स्वभाववैलक्षण्यमस्ति पुरुषशरीरं भोगायतनं वर्तते ततः निष्पद्यमानं केशनखादिकं कस्यापि भोगायतनं न केशनखादिषु उत्पन्नेषु सत्सु केशनखादीनाम् उत्पत्त्यनन्तरं तेषाम् उत्पन्नानां किं छेदनभेदनादिकं यदा क्रियते तदा कस्यापि प्राणिनः पीडा न जायते खलु तस्मात् तेषां भोगायतनत्वं नास्ति अतः महाश्चायं परिणामकृतः स्वभावविप्रकर्षो वर्तते पुरुषादीनां केशनखादीनां च स्वरूपादिभेदात् तस्मात् विलक्षणयोः कार्यकारणभावो वर्तते तथा गोमयादीनां वृश्चिकादीनां च अत्यन्तसारूप्ये च प्रकृतिविकारभावे एव प्रलीयेत अत्यन्तसारूप्यं तु केनापि न प्रष्टव्यम् उपादानोपादेय भावस्थले तर्हि उपादानोपादेय भाव एव न स्यात् इति अथोच्येत अस्ति कश्चित् पार्थिवत्वादिस्वभावः पुरुषादीनां केशनखादिषु अनुवर्तमानो गोमयादीनां वृश्चिकादिषु इति पश्यन्तु भवता यत् स्थलं प्रदर्शितं तत्रापि कश्चित् धर्मः अनुवर्तमानः दृश्यते खलु पार्थिवत्वम् इदानीं केशनखादीनां प्रति पुरुषस्य उपादानत्वं नाम शरीरस्यैव उपादानत्वं भवतु शरीरस्यैव अभिप्रेतं मया शरीरञ्च भोगायतनमिति कृत्वा वैलक्षण्यमुक्तं तस्य शरीरस्य पार्थिवत्वं तत्र केशनखादिषु अनुवर्तते
इति दृश्यते किल इति। अस्ति कश्चित् पार्थिवत्वादिस्वभावः पुरुषादीनां केशनखादिषु अनुवर्तमानो गोमयादीनां वृश्चिकादिषु तत्रापि अनुवर्तमानो दृश्यते इति चेत् वयमपि वदामः ब्रह्मणोऽपि तर्हि सत्तालक्षणस्वभावः आकाशादिषु अनुवर्तमानो दृश्यते जातम्। एवञ्च सत्तानुवृत्तिमात्रेण उपादानोपादेय भावः अत्र योजनीयः। इदं तु अस्माकं प्रसिद्धं सत्तालक्षणस्वभावः अनुवर्तमानो वर्तते सन्घटः सन्पटः इति प्रतीतिरेव तत्र प्रमाणम् इत्येवं वयं योजयितुं शक्नुमः। तस्मात् यस्य कस्यचित् धर्मस्य अनुवृत्तिमात्रेण उपादानोपादेय भावः सत्तालक्षणः नाम सत्त्वम् इत्येव सत्त्वम् इत्यर्थः। सत्स्वरूपमेव सत्त्वम् इति धर्मरूपेण धर्मात्मना यदा व्यवह्रियते तदा सत्त्वम् इति वदामः। स्वरूपमेव तत् सत्त्वं ब्रह्मणि नाम व्यावहारिकं सत्त्वं ब्रह्मणि अपि एवम् आकाशादिषु अपि वर्तते। व्यावहारिकं सत्त्वमिति न, सत्तात्रैविध्यं विचारो नायं। सत्तात्रैविध्यविचारे सत्त्वमपि नाम काचित् जातिः उभयत्र अनुगता वर्तते इति वक्तव्यं। सत्तात्रैविध्यं वयं सत्तात्रैविध्यं यदा वदामः तत्र उच्यमानं सत्त्वम् इति तु पारिभाषिकं, तद् ब्रह्मस्वरूपभूतम् इति न। तत्र किञ्चित् सखण्डधर्मः सखण्डधर्मः ब्रह्म प्रमातिरिक्त अबाध्यत्वम् अविद्यातिरिक्तकार्यजन्यत्वम् एवं रीत्या किञ्चित् सखण्डधर्मः तदादायन इदानीं ब्रह्मस्वरूपभूतमेव सत्त्वं घटादिषु अनुवर्तते सत् इति प्रतीतिसिद्धं तावदेव। उपादाने विद्यमाना जातिः उपादेये अनुवर्तते इति वक्तव्यम्। एवं न वक्तव्यम्। उपादाने विद्यमाना असाधारणजातिः इदानीं तन्तुत्वजातिः पटे नानुवर्तते खलु, एवं नियमो नास्ति। काचित् जातिः कश्चित् धर्मः इति उच्यतां, जातिरित्यपि मास्तु, कश्चित् धर्मः नाम यथा पृथिवीत्वजातिः तेन प्रदर्शिता अस्माभिः एवं तद् वक्तुं शक्यते। सत्त्वम् इत्येव उच्यते। सत्त्वम् इत्येव उच्यते, तद् अनुवर्तते इत्येतावन्मात्रेण सत्त्वं यद्यपि किं चिन्तितं सत्त्वं तत्र कल्पितं नाम धर्मधर्मिणोः भेदं प्रकल्प्य नाम तत्र धर्मं प्रकल्प्य कल्पितधर्मं धर्मं प्रकल्प्य इति न वक्तव्यं। धर्मधर्मिणोर्भेदं प्रकल्प्य इत्येव। धर्मस्तु न प्रकल्पितः, धर्मत्वं प्रकल्पितं। सत्त्वम् इति पदार्थस्तु न कल्पितः, ब्रह्मस्वरूपं तत्। सत्त्वम् इति धर्मत्वेन कल्पितं, स्वरूपमेव धर्मत्वेन कल्पितं। कल्पितत्वांशः कुत्र? सत्त्वेन, धर्मत्वे अथवा भेदे, भेदांशः कल्पितः इत्येव वक्तव्यम्। एवञ्च किं जातं तत् त्वप्रत्ययं योजयित्वा किमर्थम् उच्यते इत्युक्ते तदा एव धर्मत्वप्रतीतिर्भवति इति कृत्वा त्वम् इति योजयित्वा त्वम् इति वा तल् प्रत्ययः वा त्वप्रत्ययो वा योज्यते अस्माभिः प्रदर्शनाय धर्मत्वप्रतीत्यर्थं तावदेव। एव स्वरूपमेव तत् स्वरूपे धर्मत्वं प्रकल्प्य यदा धर्मस्य अनुवृत्तिरपेक्षते इति पूर्वपक्षी मन्यते खलु। अस्तु, धर्मस्यैव अनुवृत्तिं ब्रूमः, तत्र धर्मत्वं कल्पितं, तत् कल्पिताकल्पितसाधारण्येन वक्तव्यं, पर्याप्तं। कल्पिताकल्पितसाधारण्येन पर्याप्तं। कल्पिताकल्पितसाधारण्येन धर्मत्वं वर्तते इदानीं ब्रह्मस्वरूपे, स्वरूपसत्तायां। सा सत्ता अन्यत्र सर्वत्र अनुवर्तमाना वर्तते इति। एतावता उपादानगतः यत्किञ्चित् धर्मः अनुवर्तते चेत् उपादानोपादेय भावो भवति इति नियमो न। उपादानोपादेय भावो भवति वा न वा इत्यत्र प्रमाणान्तरं वक्तव्यम्। एवञ्च पश्यन्तु, यत्किञ्चित् धर्मः अनुवर्तते चेत् तत्सर्वम् उपादानं भवति इत्युक्ते महान् व्यभिचारो भवति लोके। यत्किञ्चित् धर्मः यत्र कुत्रापि अनुवर्तते तत्सर्वं तस्य उपादानं भवति इति अभिप्रायो न। उपादानं भवति वा इत्यत्र मानान्तरं वक्तव्यम्। उपादानत्वग्राहकं प्रमाणान्तरम् अस्ति चेत् प्रमाणान्तरेण उपादानत्वे ज्ञाते तस्य च उपादानत्वस्य निर्वाहाय यस्य कस्यापि धर्मस्य अनुवृत्तिरपि पर्याप्ता इत्युच्यते। यस्य कस्यापि धर्मस्य अनुवृत्तिमात्रेण उपादानत्वं भवति इति नोच्यते। तद् वैलक्षण्यम् अवगन्तव्यम्। उपादानत्वे मानान्तरेण सिद्धे तस्य उपपादनं कर्तव्यं। तदर्थं कस्यचित् धर्मस्य अनुवृत्तिरस्ति चेत् पर्याप्तं। तद् मयापि वक्तुं शक्यते,
सत्तालक्षणस्य धर्मस्य अनुवर्तमानत्वात् इति इदानीं समाधानं जातं। ब्रह्मणश्च उपादानत्वं श्रुत्या प्रमितं तच्च उपादानत्वम् इदानीम् उपपादनीयं। यदि सर्वथा उपपादयितुं न शक्यते तर्हि त्यक्ष्यामः, परन्तु उपपादयितुं शक्यते इदानीं सत्तालक्षणस्य धर्मस्य अनुवृत्तिमादाय, तर्हि तत् स्वीकर्तव्यम् इति शास्त्रार्थः निर्णीतः। अत्र अन्यदपि एकं चोद्यं कर्तव्यमस्ति। पूर्वपक्षिणा किं पृष्टं, विलक्षणयोः उपादानोपादेय भावो न सङ्गच्छते इति पृष्टं। चेतनत्व अचेतनत्वकृतं वैलक्षण्यमस्ति, तर्हि उपादानोपादेय भावो न भवति इति। भवता अस्य समाधानं वक्तुं किमर्थम् एतावान् श्रमः अनुभूयते, अपेक्षा एव नास्ति। अद्वैतसिद्धान्तस्य किं यदा सूक्ष्मं स्वभावं पश्यामः तर्हि सुलभतया समाधानं भवता वक्तव्यमासीत्। किं समाधानम् इत्युक्ते, ब्रह्मणः उपादानत्वं विवर्तोपादानत्वमेव अस्माकम् अभिमतं, न तु परिणाम्योपादानत्वं। परिणाम्योपादानस्थले एव एतादृशो नियमः, न तु विवर्तोपादानस्थले। अत्यन्त नाम चेतनत्व अचेतनत्वकृतवैलक्षण्यं न भवेत् इत्यादि नियमस्तु कुत्र परिणाम्योपादानस्थले एव। इदं च परिणाम्योपादानं न, अपि च प्रपञ्चोऽपि मिथ्या मायिकः। तस्मात् एतादृशप्रश्नः मम उपरि न कर्तव्यः इति ब्रह्मास्त्रं सर्वत्र प्रयोक्तुं शक्यते खलु। मिथ्याभूतस्य प्रपञ्चस्य उपादानं ब्रह्म इति मया उच्यते, तस्य परिणामोऽपि नास्ति। तस्मात् चेतनत्व अचेतनत्वकृतौ वैलक्षण्यम् अत्र उपादेयभावग्रहणे प्रतिबन्धकं नास्ति। तत्र कोऽपि क्लेशो नास्ति, वक्तुं शक्यते इति तदेव साक्षात् उच्यतां सर्वत्र। लोके तस्य व्यभिचारादिकं प्रदर्श्य यत्नः किमर्थं क्रियते इति चेत् तत्र वक्तव्यं सर्वत्र तद्ब्रह्मास्त्रं प्रथमतः न प्रयोक्तव्यम्। एकं तु विवर्तोपादानमेव ब्रह्म, न तु परिणाम्योपादानम् इति सूत्रक्रमेण न निर्णीतं। तदर्थम् अधिकरणम् एतावता न आगतमस्ति। अस्माभिस्तु सिद्धान्तः प्रकरणग्रन्थात् अधीतः वर्तते, सः अन्यो विषयः। सूत्रकारः कथं गच्छति इति उच्यमाने, सूत्रकारस्तु एतावत्पर्यन्तं तत्र जगन्मिथ्यात्वसिद्वादं वा तत्र न व्युत्पादितवान्। प्रसङ्गात् उक्तं भाष्यकारे तावदेव, सूत्रकारस्तु न व्युत्पादयति, एतावत्पर्यन्तं तत् न व्युत्पादितवान्। ब्रह्मणः उपादानत्वम् अस्ति एतावदेव निर्णीतं। प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोतात् इत्यादि अधिकरणेपि प्रकृतिरपि भवति ब्रह्म, उपादानमपि भवति। तत् कीदृशम् उपादानत्वम् इति वक्तुं सूत्रम् अस्ति वा, तत्र नास्ति। तर्हि सूत्रकारस्तु विवर्तोपादानत्वं ब्रह्मणः, न तु परिणाम्योपादानत्वम् इति एतावत्पर्यन्तं न उक्तवान्। तद्वक्ष्यते अग्रे। कृत्स्नप्रसक्तं निरवयवत्वशब्दकोपो वा इत्याधिकरणम् अग्रे आगमिष्यति, तत्र निर्णेष्यते। जगन्मिथ्यात्ववादोपि आरम्भणाधिकरणे निर्णेष्यते। इदानीं तत्सर्वम् अनुद्घाट्यैव सिद्धान्तः क्रियते। तस्मात् एवमेव व्याप्तेर्व्यभिचारं प्रदर्श्य सिद्धान्तः कृतः इति एकं समाधानम्। अपरं च समाधानं वस्तुगत्या इदं वक्तव्यम्। अत्र मया विवर्तोपादानत्वमेव ब्रह्मणः विवक्षितं, न तु परिणाम्योपादानत्वम् इत्युक्त्वा समाधानं करिष्यामि इति कश्चित् प्रवर्तते चेत् तदपि न शक्यते इति पूर्वपक्षी ब्रूयात्। यतोहि विवर्तोपादानं नाम किं भवता गृह्यते, रूप्यं प्रति विवर्तोपादानं किं, शुक्त्यवच्छिन्नं चैतन्यम् इति वक्तव्यं। तत्रापि चैतन्यस्य उपादानत्वं वक्तव्यं। तदपि न सङ्गच्छते इत्येव पूर्वपक्षी पृच्छेत्। एवं खलु, विवर्तोपादानमेव मया ब्रह्मणः विवर्तोपादानत्वमेव उच्यते, तस्मात् भवता न प्रष्टव्यम् इति तु इदानीं जल्पकथायां प्रष्टुं न शक्यते। सः नाङ्गीकरोति, स एव जेष्यति भवन्तं। एवं तत्र विवर्तोपादानत्वमेव उच्यते इति तु पारिभाषिकं जातं, स्वकीयं तत् पारिभाषिकमिति न वदामि, परन्तु तत् समर्थनीयं। विवर्तोपादानमिति किञ्चित् अस्ति इति, अस्तु समर्थनं कृत्वा वदामश्चेदपि
विवर्तोपादानं किं तत् चैतन्यमेव किल तर्हि शुक्त्यवच्छिन्नचैतन्यं रजतं प्रति उपादानम् इत्युक्ते इदम् अत्यन्तविलक्षणपदार्थः भोः रजतं प्रति उपादानत्वं न सङ्गच्छते इत्येव सः वदेत् एवञ्च तत्रापि विवर्तोपादानस्थलेपि उपादानोपादेयभावं निरूपयितुं वैलक्षण्यं परिहर्तव्यमस्ति वैलक्षण्ये सति उपादानोपादेयभावो न भवति इत्ययं प्रश्नः विवर्तोपादानोपादेयभावस्थलसाधारणः तत्रापि अयमेव प्रश्नः अस्ति तर्हि विलक्षणयोरपि कार्यकारणभावो भवति इति तु पूर्वपक्षिणा प्रदर्शितां व्याप्तिम् उन्मृद्य तत्र व्यभिचारं प्रदर्श्य एव समाधानं वक्तव्यम् इति कृत्वा आचार्यः किं करोति दृश्यते तु इत्यनेन व्याप्तिमेव व्यभिचारयति प्रथमतः अत्र विवर्तोपादानत्वमेव ब्रह्मणः इत्युक्त्वा अग्रे न गन्तुमिच्छति इति ज्ञातव्यं तस्मात् इत्थमेव समाधानग्रन्थः प्रवृत्तः जातं खलु अग्रे गच्छामः इतः परं पृच्छति सिद्धान्ती पृच्छति पूर्वपक्षिणं विलक्षणत्वेन च कारणेन ब्रह्मप्रकृतिकत्वं जगतो दूषयता किम् अशेषस्य ब्रह्मस्वभावस्य अननुवर्तनं विलक्षणत्वम् अभिप्रेयेत उत यस्य कस्यचित् अथ चैतन्यस्य इति वक्तव्यम् इदानीं पश्यन्तु सिद्धान्ती पूर्वपक्षिणं दूषयति विकल्प्य दूषयति त्रेधा विकल्पः क्रियते अत्र भवता उपादानोपादेयभावो न घटते ब्रह्मप्रपञ्चयोः इत्युक्तं तत् केन कारणेन किं ब्रह्मगतस्य अशेषस्य स्वभावस्य प्रपञ्चे अननुवर्तमानत्वात् ब्रह्मणः उपादानत्वं न भवति इत्युच्यते वा उत यस्य कस्यापि धर्मस्य अननुवर्तमानत्वात् कस्यचित् धर्मस्य अननुवर्तमानत्वात् ब्रह्मणः उपादानत्वं न घटते इति वा अथवा चैतन्यस्य अननुवर्तमानत्वात् ब्रह्मणः उपादानत्वं न घटते इति उच्यते वा इति त्रेधा प्रश्नः क्रियते प्रथमे विकल्पे समस्तप्रकृतिविकार उच्छेदप्रसङ्गः प्रथमे विकल्पे प्रथमविकल्पः कः आसीत् ब्रह्मगतस्य अशेषस्य धर्मस्य प्रपञ्चे अननुवर्तमानत्वात् ब्रह्मणः प्रपञ्चं प्रति उपादानत्वं न घटते इति एवं यदि वक्तव्यं भवता तर्हि अस्य तर्कस्य पृष्ठभूता व्याप्तिः का भवति यत्र यत्र उपादानोपादेयभावः तत्र उपादानगतस्य अशेषस्य धर्मस्य उपादेयेध अनुवृत्तिरपेक्षते इति एवं व्याप्तिः सम्यक् वक्तव्या उपादानोपादेयभावः इति कथनापेक्षया यत्र यन्निरूपितम् उपादानत्वं तत्र उपादेये अनुवृत्तियोग्य अशेषधर्मवत्वम् एवं वक्तव्यम् अथवा उपादेयं पक्षीकृत्य वदामः कथञ्चित् वदन्तु विषयस्तु अयमेव लोके तथैव अपेक्षते उपादानगताः सर्वे धर्माः उपादेये अनुवर्तन्ते चेदेव उपादानोपादेयभावः इति वक्तव्यम् एवं तु नास्ति लोके कुत्रापि तर्हि उपादानोपादेयभावो न स्यात् यतः उपादाने विद्यमानस्य अशेषस्य धर्मस्य उपादेये अनुवृत्तिर्न दृश्यते क्वापि प्रथमे विकल्पे समस्तप्रकृतिविकारभावोच्छेदप्रसङ्गः न हि असत्यतिशये प्रकृतिविकारभावः इति भवति असत्यतिशये इत्युक्ते कश्चित् अतिशयः उपादेये अपेक्षते कश्चित् अतिशयः उपादेयस्य उपादानापेक्षया अपेक्षते अन्यथा उपादानोपादेयभावो न भवति कश्चित् अतिशयो नाम कः अर्थः तत्र अविद्यमानः कश्चन स्वभावः इत्यर्थः मृदि अविद्यमानः कश्चित् स्वभावः घटे अपेक्षते तन्तुषु अविद्यमानः कश्चित् स्वभावः पटे अपेक्षते तदा एव उपादानोपादेयभावः न हि असत्य अतिशये प्रकृतिविकारभावः इति भवति इति द्वितीये च असिद्धत्वम् इति यस्य कस्यचित् धर्मस्य अनुवृत्तिरपेक्षते तावता उपादानोपादेयभावो निर्वोढुं शक्यते ब्रह्मगतस्य कस्यापि धर्मस्य प्रपञ्चे अनुवृत्तिर्नास्ति इत्युच्यते नास्ति इति कृत्वा उपादानोपादेयभावो न भवति इति भवताम् आशयश्चेत् तदयुक्तं यतोहि द्वितीये च असिद्धत्वम् असिद्धो हेतुः भवता आपाद्यते
असिद्धेन हेतुना भवता साध्यं साध्यते। दृश्यते हि सत्तालक्षणो ब्रह्मस्वभावः आकाशादिषु अनुवर्तमानः इत्युक्तम्। एवञ्च भवतां स्वरूपासिद्धिः ब्रह्मगतस्य कस्यापि धर्मस्य अननुवर्तमानत्वात् इत्ययं हेतुः असिद्धः, यतोहि सत्तालक्षणः स्वभावः अनुवर्तते इत्युक्तम्। तृतीये तु दृष्टान्ताभावः। तृतीयं किं? ब्रह्मगतस्य चैतन्यरूपस्य धर्मस्य प्रपञ्चे अनुवृत्तिर्न भवति, तस्मात् ब्रह्मणः प्रपञ्चोपादानत्वं नास्ति इत्युच्यते चेत् दृष्टान्तो न भवति। किं हि यत् चैतन्येन अनन्वितं तद् अब्रह्मप्रकृतिकं दृष्टम् इति ब्रह्मवादिनं प्रत्युदाह्रियेत समस्तस्य वस्तुजातस्य ब्रह्मप्रकृतिकत्वाभ्युपगमात् इति। मां प्रति भवता किम् आपादयितुं शक्यते? एवम् आपादयितुं न शक्यते इति। यतोहि दृष्टान्तो नाम स्थलं यत्र इदम् आपादनं कर्तव्यं तत् स्थलं भवता प्रदर्शयितुं न शक्यते इति। यतोहि ब्रह्मगतस्य चैतन्यस्य अत्र अनुवृत्तिर्नास्ति, तथा प्रदर्शनीयं खलु। पश्यतु, किं हि यत् चैतन्येन अनन्वितं तद् अब्रह्मप्रकृतिकं दृष्टं। किञ्चित् वस्तु भवता प्रदर्शनीयं यत् ब्रह्मप्रकृतिकं न, चैतन्येन अन्वितमपि न, एवं प्रदर्शनीयं। ब्रह्मगतस्य चैतन्यस्य प्रपञ्चे अनुवृत्तिर्वक्तव्या, नो चेत् ब्रह्मणः प्रपञ्चं प्रति उपादानत्वं न घटते इति वक्तव्यं चेत् भवता तादृशं किञ्चित् वस्तु प्रदर्शनीयं यत् ब्रह्मप्रकृतिकं न। घटः भवति खलु, इदानीं चैतन्यान्वयाभावेन ब्रह्माप्रकृतिकत्वं साध्यते। सिद्धान्ति अभिमतं वक्तव्यं। सिद्धान्ते तु ब्रह्मणः घटस्य ब्रह्मप्रकृतिकत्वं नास्ति इति न वदति। अस्तु आचार्यः, तर्हि सिद्धान्तेनापि एवं वक्तुं न शक्यते खलु। नाम नैयायिकैः एवं नाङ्गीकृतं, घटेपि चैतन्यमस्ति। नैयायिकेन अङ्गीकृतमिति भवतु। नैयायिकेन ब्रह्मप्रकृतिकत्वं कस्यापि नोक्तम्। अस्मान् प्रति तेन आपादनीयं खलु। इदानीं चैतन्येन अनन्वितम् अब्रह्मप्रकृतिकं व्यतिरेकप्रदर्शनीयः किञ्चित् वस्तु भवता प्रदर्शनीयं यद् ब्रह्मप्रकृतिकं न, चैतन्येन अन्वितमपि न। नाम इदानीं चैतन्यान्वयाभावं हेतुकृत्य ब्रह्माप्रकृतिकत्वं साध्यते। तर्हि किं कर्तव्यं? लोके प्रदर्शनीयं भवता व्याप्तिर्दर्शनीया खलु। चैतन्येन अनन्वितं चेत् तद् ब्रह्मप्रकृतिकं न भवति। यथा घटः चैतन्येन अनन्वितं ब्रह्मप्रकृतिकमपि न, एवं वक्तुं शक्यते वा? ब्रह्मप्रकृतिकमपि न इति अहं न अङ्गीकरोमि, तदपि ब्रह्मप्रकृतिकमेव। एवं नाम हेतुर्नास्ति चेत् तदेव उक्तं, तावदेव उक्तं। भवता तादृशं किञ्चित् प्रदर्शनीयं यत्र चैतन्यं न अनुगतं ब्रह्मप्रकृतिकमपि न भवति। यथा घटः इति वक्तुं न शक्यते, घटस्तु ब्रह्मप्रकृतिकः मम दृष्ट्या। तर्हि मां प्रति भवता आपादनीयं चेत् हेतुरस्ति वा इति पृच्छेत् खलु सः। किं? चैतन्यान्वितत्वं घटे, चैतन्यान्वितत्वं नास्ति। घटे अस्ति वा? नास्ति चेत् कथं ब्रह्मप्रकृतिकत्वं वक्तव्यं तेन? तथा नास्ति भोः। अत्र कथमस्ति स्थितिः? चैतन्यस्य अन्वयः अपेक्षते, तदा एव ब्रह्मगतस्य चैतन्यस्य एव अनुवृत्तिः प्रपञ्चे अपेक्षते, तदा एव ब्रह्मप्रकृतिकत्वम् इति खलु पूर्वपक्षिणाम् आशयः। ब्रह्मगतस्य चैतन्यस्यैव अनुवृत्तिः प्रपञ्चे अपेक्षते, नो चेत् तस्य ब्रह्मप्रकृतिकत्वं न भवति इति मां प्रति पूर्वपक्षिणा वक्तव्यम्। एवं मां प्रति वक्तुं तेन कीदृशम् आपादनं कर्तव्यं तादृशं किञ्चित् प्रदर्शनीयं। चैतन्यस्य अनुवृत्तिर्न स्यात् तर्हि ब्रह्मप्रकृतिकत्वं वक्तुं न शक्यते। यथा कश्चित् पदार्थः प्रदर्शनीयः तादृशः, यथा पश्य अत्र चैतन्यस्य अनुवृत्तिर्नास्ति, ब्रह्मप्रकृतिकमपि न, तस्मात् प्रपञ्चः ब्रह्मप्रकृतिको न इति आपादनीयं त्वया। तन्न कर्तुं शक्यते दृष्टान्ताभावादिति। तृतीये दृष्टान्ताभावः। किं हि यत् चैतन्येन अनन्वितं
तद् अब्रह्मप्रकृतिकं दृष्टम् इति ब्रह्मवादिनं प्रत्युदाह्रियेत। ब्रह्मवादिनं प्रति इति कथनस्य आशयकः समस्तस्य वस्तुजातस्य ब्रह्मप्रकृतिकत्वाभ्युपगमात्। ब्रह्मवादी नाम तादृशः ब्रह्मवादी कीदृशः समस्तस्य वस्तुजातस्य जन्यस्य ब्रह्मप्रकृतिकत्वम् अभ्युपगतं तेन तावदेव तत्र तदपेक्षया तात्पर्यं नास्ति। एवञ्च अन्ततो गत्वा किं वक्तव्यं ब्रह्मगतः कश्चित् स्वभावः प्रपञ्चे अनुवृत्तो भवेत्। कश्चिदपि स्वभावः ब्रह्मगतः प्रपञ्चे न अनुवृत्तश्चेत् कथं ब्रह्मप्रकृतिकत्वं प्रपञ्चस्य इति प्रष्टुं शक्यते। तथा तु नास्ति। सत्तालक्षणस्वभावस्तु अनुवृत्तो वर्तते इति उक्तमेव। आगमविरोधस्तु प्रसिद्ध एव। चेतनं ब्रह्म जगतः कारणं प्रकृतिश्च इत्यागमस्य आगमतात्पर्यस्य प्रसादितत्वादिति। आगमविरोधस्तु नाम आगमबाधः भवता अनुमानेन यदा प्रपञ्चः ब्रह्मप्रकृतिको न इति साध्यते तत्र आगमविरोधो भवति, आगमबाधो भवति इति तु उक्तमेव। आगमेन प्रपञ्चस्य ब्रह्मप्रकृतिकत्वोक्तेः आगमविरोधस्तु प्रसिद्ध एव। चेतनं ब्रह्म जगतः कारणं प्रकृतिश्च इति आगमतात्पर्यस्य प्रसाधितत्वात्। कुत्र प्रकृत्यधिकरणे प्रसाधितत्वात्। यत्तु उक्तं परिनिष्पन्नत्वात् ब्रह्मणि प्रमाणान्तराणि सम्भवेयुः इति तदपि मनोरथमात्रम्। इदं पूर्वमेव तत्र परिनिष्ठितत्वादेव तत्र तर्ककृतानाम् आक्षेपाणाम् अपि स्थानमस्ति इत्युक्तं। स्थानमस्ति परन्तु तस्य त्यागोपि कर्तुं शक्यते। तुल्यबलं तु नास्ति। यतोहि आगमेन निर्णीयमाने वेदार्थे तत् प्रतिरोद्धुं न शक्यते तर्केण। यतोहि परिनिष्पन्नत्वेपि रूपाद्यभावात् तत्र प्रमाणान्तरस्य विषयो न भवति इति कृत्वा तदुच्यते। तदपि मनोरथमात्रं। रूपाद्यभावाद्धि न अयमर्थः प्रत्यक्षस्य गोचरः लिङ्गाद्यभावाच्च न अनुमानादीनाम्। आगममात्रसमधिगम्य एव तु अयमर्थो धर्मवत्। वस्तुगत्या पर्यालोच्यमाने आगममात्रसमधिगम्यः यः अंशः अन्ततो गत्वा अस्माभिर्व्युत्पाद्यते सः आगममात्रसमधिगम्यः। तर्ककृता तु शङ्का तु भवति तावदेव। समधिगमः निश्चयस्तु आगमेनैव कर्तव्यः न अन्येन प्रमाणेन। तर्केणापि कश्चित् निश्चयो भवति, आगमेनापि कश्चित् निश्चयो भवति इति न। तर्कस्तु किं कुर्यात् अत्र समबलं कञ्चन निश्चयं न सम्पादयिष्यति तर्कः। किं तर्हि तर्को नाम तर्ककृतम् अनुमानमिति। तर्कस्तु प्रमाणमेव न, तर्कोपष्टब्धम् अनुमानं। किञ्चित् निश्चयं कुर्याद् वा इत्युक्ते न कुर्यात्। विपरीतपक्षस्य सम्भावनां जनयेत् तावदेव। विपरीतपक्षो नाम ब्रह्मणः प्रपञ्चोपादानत्वं नास्ति इति पक्षः। तस्मिन् पक्षे सम्भावनां जनयेत्। तां सम्भावनाम् आदाय केनचित् प्रश्नः कर्तुं शक्यते। तथैव मया प्रश्नः क्रियते इति केनचित् पूर्वपक्षिणा उच्यते चेत् इत्थं तस्य परिहारोऽपि कर्तुं शक्यते इति भाष्यार्थः। आगममात्र समधिगम्य एव तु अयमर्थः। जगतः मूलकारणं किम् इत्ययमर्थः आगममात्रसमधिगम्यः। जगतः मूलकारणं किम्, उपादानं किम् इत्येते विषयाः आगममात्रसमधिगम्याः भवन्ति इति कृत्वा तत्र तर्केण विपरीतपक्षस्तु सम्भाव्यते चेदपि सा सम्भावना अस्थाने एव इति उपेक्षणीया इति आशयः। तथा च श्रुतिः नैषा तर्केण मतिरापनेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठा। कठवाक्यं प्रसिद्धमेव अस्ति। केवलेन तर्केण अत्र कोऽपि निर्णयः न कर्तव्यः इति। तर्केण मतिः तत्र निश्चयात्मिका मतिः केवलेन तर्केण आधातुं न शक्यते। प्रोक्ता अन्येनैव सुज्ञानाय प्रेष्ठा। उपदेशमुखेनैव इदम् अवगन्तव्यं। को अद्धा वेद कैः प्रवोचत् इयं विसृष्टिर्यत आबभूव इति च ऋचौ एते ऋचौ सिद्धानाम् अपि ईश्वराणां दुर्बोधतां जगत्कारणस्य दर्शयतः।
नासदीयसूक्तम् उदाहृतम्। अत्र कथमस्ति, जगतः कारणं किमिति देवाः अपि न ज्ञातवन्तः इत्येवं एवं परा काचन ऋक् इत्युक्ते दुर्विज्ञेयं तत् इति सूचयति। दुर्विज्ञेयत्वं नाम निश्चेतुमेव अशक्यत्वम् इत्यर्थो न। यदि निश्चेतुमेव न शक्यते केनापि प्रमाणेन जगत्कारणं निश्चेतुमेव न शक्यते इति नासदीयसूक्तस्य तात्पर्यं चेत् जगत्कारणत्वम् उपदिशन्त्यः श्रुतयः व्यर्थाः प्रसज्येरन्। अतः स्वतन्त्रतर्केण निश्चेतुं न शक्यते इत्यभिप्रायेण नासदीयसूक्तं योजनीयं। तस्य तात्पर्यं तथैव। तत्र ऋषयो वा कल्पादौ सृष्टिकाले ये देवाः आसन् ते महदाश्चर्यं प्राप्तवन्तः। तैः किमिदं कथमिदं कस्मादुत्पद्यते इत्येवं निर्णेतुमेव ते न शक्ताः आसन् इत्येवं वाच्यार्थः तत्र प्रतीयते नासदीयसूक्तस्य। तच्च दुर्बोधत्वे तात्पर्यग्राहकं भवति। स्मृतिरपि भवति, अचिन्त्याः खलु ये भावाः न तांस्तर्केण योजयेत् इति। ये अचिन्त्याः भावाः श्रुत्यैकसमधिगम्याः विषयाः ते केवलेन तर्केण अन्यथा कर्तव्याः न भवन्ति। अनुकूलतर्काः यदि स्फुरन्ति तर्हि ते योजनीयाः, प्रतिकूलतर्काः निराकर्तव्याः। न तु प्रतिकूलतर्कम् आदाय किञ्चित् अनुमानं पुरस्कृत्य प्रतिकूलतर्कैः विपरीतपक्षस्तु न निर्धारणीयः। प्रतिकूलतर्कोपष्टब्धेन अनुमानेन विपरीतपक्षो न निर्धारणीयः, किन्तु प्रतिकूलपक्षास्तु निराकर्तव्याः। अनुकूलतर्कैः श्रुतिः समर्थनीया इत्येव। कुत्र? अचिन्त्येषु विषयेषु। अचिन्त्यत्वं नाम श्रुत्यैकसमधिगम्यत्वम्। अचिन्त्याः खलु ये भावाः न तांस्तर्केण योजयेत्। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते इति च। अस्तु, अद्य एतावदेव वदामि, यतः 8:00 जातम्। ओम शन्नो मित्रस्सन्नो शन्नो जलपरिमा शन्नो बृहस्पतिः, तन्नो विष्णुः प्रणः नमो ब्रह्मणे नमस्ते वायोतमेव प्रत्यक्षम्।